ओम श्री गुरुभ्यो नमः। हरि ओम मित्रजिनः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, दर्जनाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, लोकिताय नमः, नरसिंहाय नमः, चिताय नमः, धनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः, कृष्णतोषविशाखाः ये देवं बालकाः ब्रह्मकर्मसमारभे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोदक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लवनाम संवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं मन विशेषनिष्ठायामस्यां च पद्धतो यजमानस्य गोत्रस्य नाम्यस्य गौतमसुभद्रस्य गोपालाचरणं सत्यवतीनं च यामिनीनं च धामिनीनं च ब्रह्माणं गौतमसुभद्रस्य परिरामाचरणं च लक्ष्मीनरसिंहानं च ब्रह्माणं गौतमसुभद्रस्य कृष्णमाचरणं च सूर्यवनं च ऐश्वर्यनं च हेमन्तं च ब्रह्माणं ब्रह्मसुभद्रस्य अमरदीप्तं च कल्याणं च अक्षतलक्ष्मं दितिकानं च कुटुम्बानां सनातनगोत्रस्य अशोकचरणं च लक्ष्मीवायनं सन्तोषकुमारं च नवज्योतिनं च कार्तिकेयनं च भानुप्रियानं स्वाधीनं च कुटुम्बानां उपनीलगोत्रस्य अशोकयादवनं च रूपालिनं च कौशिकनं च तोरलयादवनं च कुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनं च वैशरणं च कुटुम्बानां पालकुलगोत्रस्य वेंकटरमणारेड्डं च श्रीदेवीनं च साईमनस्विनं साईमनोजनं च कुटुम्बानां चिरसारगोत्रस्य नारायणनं च अन्नपूर्णानं च शशाङ्कनं च कृष्णसायनं च कुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डं च उमानं च साईकृतं रेड्डं च कुटुम्बानां मेघनगोत्रस्य शरच्चन्द्ररेड्डं सुप्रियनं च विगनं च शोभानं च भगवान् रेड्डं च कुटुम्बानां कुलधनगोत्रस्य हर्षवर्धन रेड्डं च मनीषनं च नरसिंहरेड्डं विजयमासनं च कुटुम्बानां साङ्ख्यनगोत्रस्य श्रीशरणं च विजयलक्ष्मणं श्रीकान्तं च अनुजनं च वर्णिकानं श्रीनाथनं त्रवन्तिनं सहस्रं त्रयब्रह्माणं कश्यपगोत्रस्य मुकेश जयसिंहं च सूर्यनं च विकासं अभिषेकं सहब्रह्माणं चर्वनगोत्रस्य महिपालरेड्डं च मञ्जरणं च यशवन्तरेड्डं कवितानं सहब्रह्माणं सौरसेनगोत्रस्य मनोचरणं च गदाधरं च विष्णुनं च बाजीवेङ्कटं सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणानं च लक्ष्मणं सहकुटुम्बानां अपोनस्य गोत्रस्य श्रीकृष्णं च हेमधनं सहकुटुम्बानां वैद्युतिमहर्षिगोत्रस्य विजयकुमारं च कल्याणनं च विष्णुवाटिकानं च यवनचौर्यानं सहकुटुम्बानां विकर्षद्गोत्रस्य विकासनं च पावनं च लक्ष्मीश्रीनं च वैभवनं च कुटुम्बानां नक्षत्रगोत्रस्य भानुशङ्करनयनं च अनितनयनं च रवि आनन्दनयनं मनीषनयनं च कुटुम्बानां नक्षत्रगोत्र विगुलपालगोत्रस्य मल्लेशनं च नागमणिनं च परमेश्वरं साहित्यनं च माधवनं च कुटुम्बानां विपलगोत्रस्य नागवेङ्कटसन्दीपनं च मोनिकनं च ज्ञानजतीन्द्रानं च वेङ्कटरमणं च श्यामलानं च कुटुम्बानां क्षणकुलगोत्रस्य नरेशं च नागरायणं च मनेश्वरं च अक्षिणं च मन्वितं च मनम्मनं च कुटुम्बानां पैडिपालगोत्रस्य बाबुराणं च शिवकुमारनं कृष्णकिरणं च विवेकादिनं दीप्तिमदनं च दियानं च रविधरं च कुटुम्बानां पशुपनीलगोत्रस्य सत्यनारायण चन्द्रकरणं च नवीनकुमारनं सुनीतनं च हर्षं दक्षिणनं च कुटुम्बानां यानकुलगोत्रस्य मोहनरेड्डं च वाणिनं च ऋषिकेशरेड्डं च कुटुम्बानां चरवनगोत्रस्य वेणुगोपालरेड्डं च उमादेवीनं च हर्षवर्धन रेड्डं च हरिवर्धन रेड्डं च कुटुम्बानां पशुपनीलगोत्रस्य शिवप्रसादनं च स्वाधीनं च सौरदीजं सुब्बारणं च वेङ्कटरमणं च कुटुम्बानां भारद्वाजगोत्रस्य हरिरामनं च श्रीधरनं च वेङ्कट श्रीकान्तं च कुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडं च ऋषिधरगौडं च सतीशगौडं च चरितानं च आदित्यगौडं च कृतिकानं च विनयकुमारगौडं च
अवंतिकानं सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौण्डन्यस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसागौण्डन्यस्य श्राव्यानं सह कुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौण्डन्यस्य स्वरूपिणन्यस्य साहित्यगौण्डं सह कुटुम्बानां संगीतानं सह कुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमूर्तिनं शरणनन्दस्य पाल्गुणं सह कुटुम्बानां रामानुजगोत्रस्य संदीपनन्दस्य श्रावणनन्दस्य श्रेयांसनं सह कुटुम्बानां पार्श्वब्रह्मक्षगोत्रस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य आकाङ्क्षनं सह कुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनन्दस्य अकुलादेवीनन्दस्य वृद्धेनन्दस्य सुष्मानन्दस्य निर्वेदं सह कुटुम्बानां नागस्य गोत्रस्य शान्तिस्वरूपाचरणन्दस्य प्रवारणमयानं ऋषीनं सह कुटुम्बानां विष्णुकुलगोत्रस्य ईश्वरानन्दस्य सत्यवतीनन्दस्य लोकेशनन्दस्य नन्दितनन्दस्य गुरुशरणन्दस्य मिहिरानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धिनन्दस्य नेतृनन्दीश्वरनं सह कुटुम्बानां आत्रेयगोत्रस्य सूर्यनारायणमूर्तिनं कर्णशरणं सह कुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य प्रत्येकं सायक्षितानं सह कुटुम्बानां मुक्तिनिर्गोत्रस्य शिवशङ्करनन्दस्य जोषणन्दस्य सायिष्ठानन्दस्य अभिरानं सह कुटुम्बानां नीलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती किरणमयनन्दस्य साम्यनं सह कुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियाङ्कानन्दस्य इक्षितानन्दस्य जयरामनं सह दक्षिणमहामनगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजनन्दस्य मिहिरानन्दस्य गौतमनं सह कुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दस्य सुवर्णानन्दस्य संजयनं सह कुटुम्बानां वार्धुरगोत्रस्य शाम्बशिव दीपकनन्दस्य शरदनन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनं सह कुटुम्बानां वसिष्ठमहर्षिगोत्रस्य साहित्यनन्दस्य श्रावणनन्दस्य रिहानं सह कुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन रावणन्दस्य रेणुकानन्दस्य आयुर्दीक्षानन्दस्य प्रीतिनं सह कुटुम्बानां चिन्नकुलगोत्रस्य संतोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटरमणानन्दस्य सह कुटुम्बानां गौतमगोत्रस्य भट्टाभिरामाचरणस्य माधवेनं सह कुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्दस्य रामानीलानं सह कुटुम्बानां आत्रेयगोत्रस्य हेममञ्जनन्दस्य लक्ष्मीविजयानन्दस्य लक्ष्मीवृक्षणं सह कुटुम्बानां गोत्रस्य रवीन्द्रनाथट्टं सुभाषणं स्नेहर्गारट्टं कार्तिकारट्टं रामसुब्बारट्टं नागलक्ष्मणं सह कुटुम्बानां कश्यप ऋषिगोत्रस्य रविशरणं सह कुटुम्बानां कश्यप ऋषिगोत्रस्य रवीन्द्रकुमारनन्दस्य उमानन्दस्य ऋतुर्नं मानसनं सह कुटुम्बानां मुक्तिमणिगोत्रस्य रजनीबाईनन्दस्य भाग्यानन्दस्य श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रनं सह कुटुम्बानां सोमराजगोत्रस्य इंदिराबाईनन्दस्य मोहन शिवकुमारन श्रुतिनं अभिषेकनं सह कुटुम्बानां पुरीगोत्रस्य राजेन्द्रनन्दस्य निर्मलं निकेशं रणेशं सह कुटुम्बानां कोसारगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य आदित्यनं रियांसं सह कुटुम्बानां भारद्वाजगोत्रस्य अत्युषानन्दस्य उमानन्दस्य विनायकनं सह कुटुम्बानां मार्कण्डेयगोत्रस्य महेश्वरनं श्रीकान्तनन्दस्य महेश्वरनन्दस्य अक्षितं आरुष्णं सह कुटुम्बानां जोलगोत्रस्य यशमानन्दप्रताप्यदनन्दस्य सदनानन्दस्य श्रेयान्त्यदनन्दस्य दीर्घयदनं सह कुटुम्बानां अश्वनेयगोत्रस्य अशोककुमारनन्दस्य शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य दियानन्दस्य सिंहनं सह कुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्दस्य मंजुलानन्दस्य निरदानन्दस्य देवश्रीनन्दस्य मेरश्रीनं देवांशं सह कुटुम्बानां बडगरगोत्रस्य सत्यवतीदेवीनन्दस्य मणिकुमारनन्दस्य श्रीगौरीनन्दस्य निष्कलञ्च अर्जुननन्दस्य
पार्थसारथिनम्निस्य वीरनं सहकुटुम्बानां तोगर्लगोत्रस्य दयानन्दयादनम्निस्य वरलक्ष्मीनम्निस्य वाणिज्यनन्दनम्निस्य नागराजयादनं सहकुटुम्बानां वरमालगोत्रस्य रोचनम्निस्य रोशनम्निस्य इंदुनम्निस्य अक्षितानम्निस्य निष्ठानं सहकुटुम्बानां अनुकुलगोत्रस्य साईकरण्यस्य प्रतिभानं षण्मुखनन्दनं सहकुटुम्बानां भूषणगोत्रस्य नरसिंहनन्दस्य विजयलक्ष्मण चंद्रशेखर व्रतानं सहकुटुम्बानां भूषणगोत्रस्य वीरश्रीनन्दस्य राजनन्दस्य चन्द्रहासनस्य पुनर्नवीनं सहकुटुम्बानां भारद्वाजगोत्रस्य रतनबालाजनं संध्यानं ऐश्वर्यमचिदानं कार्तिकेयजनं सहकुटुम्बानां जमदग्निगोत्रस्य शङ्कररामनन्दस्य शोभा राणीनन्दस्य शिवकुमाररामस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनं प्रियानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमाररामस्य निकितानन्दस्य हर्षवर्धनं सहकुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसाद रेड्डनं ज्योतिर्नित्येन्द्रप्रसाद विनीतनं सहकुटुम्बानां मृदुरामगोत्रस्य जयकुमार लतादेवीनन्दस्य सारजानं आर्यनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगौडनन्दस्य काव्यनन्दस्य प्रणवीनन्दस्य यशस्विनं सहकुटुम्बानां मारुतगोत्रस्य हनुमन्तरावनन्दस्य लक्ष्मीनन्दस्य पार्थनन्दस्य स्वातिनन्दस्य रुक्मिणनायकनं सहकुटुम्बानां सनातनगोत्रस्य रघुचारिणं लावण्यं दीपकनन्दस्य पवनं सिन्धुचारिणं सहकुटुम्बानां सनातनगोत्रस्य लोकाश्रीनन्दस्य अरुणनन्दस्य वेन्नलानन्दस्य देयम्मनं सहकुटुम्बानां कुणुगुणवल्लगोत्रस्य कोटेश्वर रामेश देशकुमारनन्दस्य वेङ्कटसायिनमर्जितानं सहकुटुम्बानां गार्ग्यगोत्रस्य संध्याराणीनन्दस्य रविनन्दस्य भास्करनं सहकुटुम्बानां पालकयगोत्रस्य सोमयनन्दस्य रूपादेवीनन्दस्य शरण्यनन्दस्य लितीशनं गिरीशनं सहकुटुम्बानां शिवगोत्रस्य साईकिरणनन्दस्य हेमलतनं शैलजनं वर्धनं सहकुटुम्बानां मुद्रुपालगोत्रस्य सुधाकररेड्डनन्दस्य सरोजनन्दस्य विजयकृष्णनन्दस्य दिव्यानं स्वराबेबिनं मयूखनं सहकुटुम्बानां टमुटुरगोत्रस्य वरुणकुमारनन्दस्य पुष्पानन्दस्य संघ्यानन्दस्य मदनमोहनरेड्डनन्दस्य भूलक्ष्मीदेविनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य रचक्रमोनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनमोहनं सहकुटुम्बानां सनातनगोत्रस्य सिद्धार्थनन्दस्य प्रियदर्शननन्दस्य शोभारण्यं सहकुटुम्बानां मधुनूलगोत्रस्य रामभूपालरेड्डनन्दस्य श्रावणनन्दस्य गोवर्धनरेड्डनन्दस्य विजयलक्ष्मणं सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणीश्वरनन्दस्य विनीतनं रतीशनं सहकुटुम्बानां कुमुनलगोत्रस्य अच्युतरेड्डनन्दस्य पद्मानन्दस्य राजेशरेड्डनन्दस्य अमृतानं सहकुटुम्बानां पितपालगोत्रस्य रविशङ्करनन्दस्य रजनीनन्दस्य महेश्वरनन्दस्य विजयलक्ष्मीनं सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनन्दस्य निर्मलरवीन्द्रं सहकुटुम्बानां निर्मलानन्दस्य अभिजितं सहकुटुम्बानां भारद्वाजगोत्रस्य मधुनारायणनन्दस्य निखिलानं सहकुटुम्बानां राजपुत्रगोत्रस्य रमादेवीनन्दस्य मनोजनन्दस्य सूर्यरावनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लंराजशर्मानन्दस्य मीनाक्षीदेवीनन्दस्य तेजस्विनं सहकुटुम्बानां टमुटुरगोत्रस्य सन्तोषरेड्डनन्दस्य उदयश्रीनन्दस्य हंसनीरेड्डं प्रसिद्धरेड्डं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासन्तिगौडनन्दस्य साहित्यनं दीपज्योतं दक्षिणं सावित्रिनं सहकुटुम्बानां मनुमण्डलस्य वीरप्रभुनन्दस्य चैतन्यनन्दस्य आरुष्टनन्दस्य निर्वाणं सहकुटुम्बानां गोत्रस्य सेन्थिलकुमारं चल्लानं चौर्यकुमारं च कार्तिकेयनं सहकुटुम्बानां नागेन्द्रमहर्षिगोत्रस्य रञ्जितकुमारनन्दस्य मनीषनन्दस्य रेणुकानन्दस्य गिरिनन्दस्य द्रोणनन्दस्य गौतमकुमारं सहकुटुम्बानां गौतमगोत्रस्य फणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनागरदेशं सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादनं कलावतीनं सहकुटुम्बानां नन्दगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणिनन्दस्य
नम्यस्य सृजनवर्मा नम्यस्य लक्ष्मीसृजनमयनं ऋषिनं सहकुटुम्बानां वशिष्ठोदरस्य वेङ्कटसोमराजनम्यस्य शिल्पानन्दस्य दियानन्दस्य अर्जुनं सहकुटुम्बं श्रीवत्सलगोत्रस्य जगन्मोहननम्यस्य भावननं सायमानसनम्यस्य भारतनं सहकुटुम्बानां अर्जुनगोत्रस्य श्रीकल्याणनम्यस्य सोदारायणनम्यस्य श्रीवैष्णवेनं सहकुटुम्बानां रेणुलगोत्रस्य अश्विननम्यस्य पावननम्यस्य तीर्थनम्यस्य रेणुशेषनं सहकुटुम्बानां पीतरगोत्रस्य राकेशनं सहकुटुम्बानां कोणारभद्रस्य दुर्गाप्रसादनम्यस्य चन्द्रलक्ष्मण विष्णुवेङ्कटसाईकुमारस्य शानिकगौरीप्रियनं सहकुटुम्बं सुवर्णसुभद्रस्य अग्निमित्रनम्यस्य श्रुतिनम्यस्य आरुष्टम्यस्य ज्ञानेश्वरनम्यस्य रत्नमालनं सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनम्यस्य कवितानम्यस्य गुणाद्यनम्यस्य गुणवर्धनं सहकुटुम्बानां परिगोत्रस्य अनिलकुमारनम्यस्य सत्यस्वप्ननम्यस्य दीक्षानं सुवंशिकानं चन्द्रकरानं सहकुटुम्बानां तिरुकुलगोत्रस्य मोहनरेड्डनम्यस्य श्रीधनम्यस्य श्रीलवनित्रनम्यस्य श्रीलक्ष्मणनम्यस्य राजारेड्डनं सहकुटुम्बानां कमण्डलगोत्रस्य रङ्गीगुणनम्यस्य मंगमनम्यस्य सायनं गौणं तुलसीनं सहकुटुम्बानां श्रीचन्द्रगोत्रस्य वेङ्कटगोचरं कार्तिकनम्यस्य मधुरमानम्यस्य महालक्ष्मी सायदूतनम्यस्य श्रीनिवासनत्यवतं सहकुटुम्बानां कपलगोत्रस्य राजेनम्यस्य मंगमनम्यस्य कृष्णनम्यस्य अंगमनम्यस्य श्रीकान्तनम्यस्य मुरळीनं ज्योत्सनं सहकुटुम्बानां गोत्रस्य राधाकृष्णनम्यस्य मतानम्यस्य दीपकनम्यस्य वैशालीनम्यस्य वेङ्कटरमणनम्यस्य लीलानम्यस्य सहकुटुम्बानां वसुकुरेड्डिगोत्रस्य श्रीकान्तनम्यस्य ममतानम्यस्य श्रेयानम्यस्य मुकुन्द मनोराधानं सहकुटुम्बानां कोविन्दसोत्रस्य श्रीनिवास आदनन्द कृष्णकुमारनम्यस्य ऋषिकेशनम्यस्य श्रीलक्ष्मणनम्यस्य नवीननम्यस्य अभिज्ञानं सहकुटुम्बानां रेसिद्धगोत्रस्य चन्द्रशेखरनम्यस्य मालिनीनम्यस्य साईकृष्णरेड्डनं वज्रमनं सहकुटुम्बानां भारतीयगोत्रस्य पुल्लयनम्यस्य हेमलतानम्यस्य सिद्धार्थचन्द्रनम्यस्य भार्गवनम्यस्य चारु आश्रमसुरतेजनं सहकुटुम्बानां मौलिगोत्रस्य श्रीधरगौण्डनम्यस्य रहितनम्यस्य हर्षवर्धननम्यस्य प्रणयनं सहकुटुम्बं निलिसत्यगोत्रस्य प्रभाकरेड्डनम्यस्य वाणीश्रीनम्यस्य नाग ईश्वररेड्डनम्यस्य सहकुटुम्बानां कौण्डिन्यमुनिगोत्रस्य नरसिंहनम्यस्य सुमित्रानम्यस्य लक्ष्मीपतिनम्यस्य गीतानम्यस्य वेदानाम् आराध्यनं सहकुटुम्बानां पुलिगोत्रगोत्रस्य दर्लवेङ्कटेश्वरनम्यस्य वेङ्कटरत्नगणेशनं सहकुटुम्बानां सनातनगोत्रस्य श्रीनिवासनम्यस्य पूर्णिमानम्यस्य राहुलनन्तरम्यश्रणं सहकुटुम्बानां बलिहट्टगोत्रस्य वेङ्कटेश्वरनम्यस्य लक्ष्मीनम्यस्य वेङ्कटसाहित्यनं सहकुटुम्बानां वरफलगोत्रस्य विजयकुमारनम्यस्य नागलक्ष्मणनम्यस्य सन्तोषकुमारनम्यस्य अनुषनम्यस्य सान्वीनम्यस्य श्रियानम्यस्य साईकिरणं राजेश्वरनं सहकुटुम्बं मुण्डकलगोत्रस्य नागराजनम्यस्य कृष्णवेणनम्यस्य विनीतनं अक्षितं रमणमनं सहकुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासरावनम्यस्य धनलक्ष्मीनम्यस्य आदित्यानम्यस्य पार्थसारथिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य सुनीलनम्यस्य श्रीकलानम्यस्य धीरजनं सञ्जनं सहकुटुम्बानां प्रज्ञऋषिगोत्रस्य विजयगोपालनम्यस्य लक्ष्मीकुमारनं शरच्चन्द्रनम्यस्य लास्यानम्यस्य सिद्धान्तजयचन्द्रनं सहकुटुम्बं सतीष्णसूर्यगोत्रस्य नागभूषणस्य ललितनम्यस्य वीरेन्द्रनम्यस्य सुमश्रीनम्यस्य अच्युतं मनीषम् अर्जुनं यांसं सहकुटुम्बं वेगगोत्रस्य कुमारबाबुनम्यस्य प्रशान्तनम्यस्य यजुर्वेदकुमारनम्यस्य वेङ्कटरमणनम्यस्य आनन्दम्मानं सहकुटुम्बानां संगमगोत्रस्य मधुसूदनरावनम्यस्य पद्मावतीनम्यस्य हरिप्रसादनम्यस्य मंजुलानम्यस्य गगनानम्यस्य चन्द्रप्रकाशनम्यस्य ज्योत्स्नप्रियानं देवीशनं सहकुटुम्बानां वैदिपालगोत्रस्य
अमरेन्द्ररेड्डिनन्दिस्य लिङ्गारेड्डिनन्दिस्य वसुमतीनन्दिस्य विजयभास्करेड्डिनन्दिस्य हरिप्रियानन्दिस्य तन्वीरेड्डिनन्दिस्य मन्वीरेड्डिनन्दिस्य कुटुम्बानं यशल्लवत्रस्य किरणकुमारनन्दिस्य माधवीनन्दिस्य चिन्मयायत्तनन्दिस्य लिङ्गं सुभद्रानं सहकुटुम्बानं भाग्यरवत्रस्य लिङ्गं नन्दिस्य लावण्यनन्दिस्य सञ्जनानन्दिस्य मणिहासन सहकुटुम्बानं चण्डीश्वरगोत्रस्य विवेकानन्दनन्दिस्य लीलावतीनन्दिस्य विक्रान्तनन्दिस्य पद्मिनन्दिस्य मनस्विनं मध्यनं सहकुटुम्बानं वेणुगोत्रस्य माधवीनं सहकुटुम्बराजगोत्रस्य शेखरनन्दिस्य हरिजन दीक्षानं सहकुटुम्बानं कपिलमासगोत्रस्य राजेश्वरनन्दिस्य पुष्पानन्दिस्य अभिषेकनन्दिस्य श्रुतिप्रियानं सहकुटुम्बानं मातृसुगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिदेवानन्दस्य वेङ्कटसुरस्वामिनन्दस्य लीलाहरिप्रियानं सहकुटुम्बानं मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य महारत्नं लक्ष्मीकानं च नित्यकानं सहकुटुम्बानं कविनगोत्रस्य सायनाथनन्दस्य माधवेनं सहकुटुम्बानं कराञ्चगोत्रस्य धर्मेन्द्रानं शोभानन्दस्य हर्षद्रांश राधिकानं सहकुटुम्बानं पैलुपालगोत्रस्य वरदकृष्णनन्दस्य वेङ्कटरमणानन्दस्य दुर्गालक्ष्मीनन्दस्य मणिकण्ठानन्दस्य नागलक्ष्मणं सहकुटुम्बानं बालकृष्णस्य वंशीकृष्णं च ललितानन्दस्य सहकुटुम्बानं असंस्कृतस्य पट्टाभिरामानन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यरामनं सहकुटुम्बं देशलगोत्रस्य अक्षयनन्दस्य रविधरनन्दस्य वरुणकुमारनन्दस्य तरुणनन्दस्य नन्दस्य वन्दनानन्दस्य सहकुटुम्बानं अक्षेन्द्रगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनन्दस्य साईचरणं सहकुटुम्बानं इनकुलगोत्रस्य श्रीनिवासनन्दस्य वरुणदेवनं सहकुटुम्बानं चण्डीश्वरगोत्रस्य अशोकनन्दस्य प्रेमलतानन्दस्य राहुलनन्दस्य राकेशनन्दस्य सहकुटुम्बानं श्यामलानन्दस्य निर्मलाकुमारनन्दस्य दिवाकरं सरितानन्दस्य कपिलेश्वरगोत्रस्य रमेशकुमारनन्दस्य सुभद्रानन्दस्य कार्तिकं सहकुटुम्बानं कुमारगोत्रस्य कृष्णनन्दस्य निर्मलानन्दस्य शिवानन्दस्य सहकुटुम्बानं अत्रेयगोत्रस्य आदित्यनन्दस्य निहारिकानं सहकुटुम्बानं चौलगोत्रस्य महेन्द्र यादवनन्दस्य उमाराणीनन्दस्य स्नेहानन्दस्य साईशरणन्दस्य मनीषा मल्लिकार्जुनं सहकुटुम्बानं पद्मानं सहकुटुम्बं चिरगुडगोत्रस्य श्रीधरनन्दस्य प्रसन्नलक्ष्मीनन्दस्य संतोषरेड्डिनं जयश्रेड्डिनं सहकुटुम्बं कौशिकगोत्रस्य अलोककुमारनन्दस्य संगीतकुमारनन्दस्य विमानं श्रीयाञ्चनं सहकुटुम्बानं श्रीवत्सगोत्रस्य सूर्यकुमारनन्दस्य उषानन्दस्य महातिनं सन्दीपनं सहकुटुम्बानं सनातनगोत्रस्य बालायनं जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य धनुश्रीलक्ष्मणं च नवलक्ष्मणं सहकुटुम्बानं वेदरसगोत्रस्य रामकृष्णनन्दस्य सीतालक्ष्मणस्य श्रीलक्ष्मणस्य अन्नपूर्णं सहकुटुम्बानं अर्यकपालगोत्रस्य वेङ्कटस्वामिनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य आदित्यनन्दस्य संयमनं एकप्पनं सहकुटुम्बानं अनन्तरशिवदस्य रतननन्दस्य राजेश्वरनं सहकुटुम्बानं लक्ष्मीगोत्रस्य नरसिंहनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य लक्ष्मीसायनं शरदनं सहकुटुम्बं सनातनगोत्रस्य बालयनन्दस्य जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य तनुश्रीलक्ष्मीनन्दस्य नवमिका श्रीलक्ष्मीनं सहकुटुम्बानं वेण्डिदेकलगोत्रस्य वेङ्कटरेड्डिनन्दस्य श्रीदेवीनन्दस्य अन्वितानं सहकुटुम्बानं रेजल्लगोत्रस्य राघवेश्वर राहुनन्दस्य रमादेवीनन्दस्य रविकृष्णानन्दस्य जयादेवीनन्दस्य धन्वीनागसाई श्रीनं सहकुटुम्बं प्रमिडचकलगोत्रस्य वेणुमाधवनन्दस्य मोहनीचन्द्रनन्दस्य नित्यसाई श्रीनन्दस्य जयत्रसाई श्रीनं सहकुटुम्बानं अनन्तरशिवगोत्रस्य श्रीनिवासनन्दस्य मंजुलानन्दस्य साईकृष्णानं सखिलानं सहकुटुम्बानं कश्यपशिवगोत्रस्य निखिलं समेशानं सहकुटुम्बानं पालकुलगोत्रस्य महेन्द्ररेड्डिनन्दस्य गीतानन्दस्य रजिकरेड्डिनं सहकुटुम्बानं
चंद्रज्योतस्य रविनम्यस्य राधिकानम्यस्य अविनाशनम्यस्य वीरस्वामिनम्यस्य लक्ष्मीनन्दः ब्रह्मण चौगोतस्य शंकरराजनम्यस्य जलधनस्य ओंकारन शिवनन्दः ब्रह्मण पुनिकलगोतस्य वेंकटनारायणस्य अतिसावित्रिनम्यस्य यदुराज श्रीनिवासनम्यस्य मोहनन्दः ब्रह्मण मैडिपालगोतस्य कोटवीर वेंकटसत्यनारायणस्य श्रीलक्ष्मीनम्यस्य साई दुर्गाप्रसादनम्यस्य वेंकटतेजानन्दः ब्रह्मण नागेश्वरगोत्रस्य श्रीनिवासनम्यस्य स्वातिराणीनम्यस्य ऋषिकानम्यस्य हर्षिकानन्दः ब्रह्म सत्यकर्मदशोतस्य भानुप्रकाशनम्यस्य नागरेखानम्यस्य योगान्वरनम्यस्य पाण्डुनम्यस्य भाग्यमानन्दः ब्रह्मण अक्षन्द्रवदस्य भिक्षवदनम्यस्य सत्यम्मानम्यस्य शान्तकुमारनम्यस्य साईकुमारन् स्वातिनन्दः ब्रह्मण गार्गेगोत्रस्य श्रीनिवासनम्यस्य वसन्तनम्यस्य निहितनितिञ्जयनन्दः ब्रह्मण गणापरमगोत्रस्य सायुनम्यस्य लक्ष्मीनम्यस्य हेमन्द्रप्रसादनम्यस्य साईकृतनं सङ्गीतनन्दः ब्रह्मण कौण्डिन्यगोत्रस्य पारिजातनम्यस्य वेङ्कटेशनम्यस्य मञ्जुरानम्यस्य लक्ष्मीप्रसन्ननन्दः ब्रह्मण वसुकुलगोत्रस्य प्रधानस्य नागेन्द्रनम्यस्य नितिनन्दः ब्रह्मण कौण्डिन्यगोत्रस्य वेङ्कटकृष्णफणीन्द्रनम्यस्य अञ्जनी विजयकुसुमकुमारनम्यस्य विष्णुतेजकार्तिकनम्यस्य सह ब्रह्मण कौण्डिन्यगोत्रस्य रतिर्नम्यस्य पद्मावतिनम्यस्य वाणिज्यनम्यस्य बालमहेन्द्रनन्दः ब्रह्मणि उपदाग्नेय भगवत्प्रीत्यर्थं प्रातःसन्ध्यां देवी पूर्णदेवता पूजां करिष्ये ओं ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमस्ते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नस्य सिंहासनार्थं मठनमर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आसनं समर्पयामि दुर्गास्नानं वस्त्रार्थं पुष्पं समर्पयामि यज्ञोपवीतार्थं नक्षत्रं समर्पयामि श्रीमात्रे नमः पुष्पं समर्पयामि श्रेष्ठादिव्यपुष्पादिवासिता पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिः श्रीमात्रे नमः अलङ्करणार्थं पुष्पं समर्पयामि श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ॐ प्रकृत्यै नमः विकृत्यै नमः विद्याय महाश्रद्धाय नमः विभूत्यै नमः सर्वभ्ये नमः परमात्मकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुतये नमः स्वाहाय नमः सुधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मणपुरुषाय पुष्पनमः आदित्य नमः दीप्त्याय नमः वसुधाय नमः वसुधान्याय नमः कमलाय नमः कान्ताय नमः ब्रह्माक्षय नमः गुरुसंभवाय नमः अनन्तप्रदाय नमः बुद्धये नमः अनागाय नमः योगाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः कृष्णये नमः दर्शनाथिने नमः यतिपुष्करणे नमः शान्ताय नमः कृष्णमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः श्रीवन्नयाय नमः परारोहाय नमः तत्सज्ञे नमः वसुन्धराय नमः राराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः अनाथान्यगत्ये नमः शुद्धये नमः श्रीनाथोन्याय नमः द्रुपवेशमिदानन्दाय नमः हरलक्ष्मी नमः वसुप्रदाय नमः हिरण्यवरागाराय नमः समुद्रसन्याय नमः जयाय नमः मंगलादेव्ये नमः विष्णुवक्यस्तरसिदाय नमः नारायणसमाश्रिताय नमः नरसिंहन्ये नमः सर्वभद्रवाण्ये नमः वदुर्गाय नमः महाकाले नमः परमवैष्णवाय नमः त्रिकालसम्पन्नाय नमः वाणेश्वर्ये नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्कराचार्याय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः रुद्रोत्तमाय नमः अजोषिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः जयेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः श्रीनाथ्ये नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि रूपम्
श्रीमात्रे नमः धूमाग्रापयामि श्रीमात्रे नमः धूपमाग्रापयामि साक्षात् श्रीगन्धस्य नैवेद्यं ओं भूर्भुवस्वः अक्षवितुर्वरेण्यं भर्गोतेन परिशिञ्चामि अमृतमस्तमृतोपस्तरणमसि शुद्धासनेन समर्पयामि श्रीमात्रे नमः ताम्बूलार्थं नक्षदानं समर्पयामि कर्पूरं नीराजनम् नीराजनन्तरं शुद्ध आचमनीयं समर्पयामि मंत्रवत्तमं राजाधिराजाय नमो वयं वै श्रवणाय कुर्महे समें कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणोद्दातुर्वेराय वै श्रवणाय महाराजाय नमः तद्ब्रह्म ओं तद्वायुः ओं तदात्मा ओं तत्सत्यम् ओं तत्सर्वम् ओं तत्पुरोगमान्तःसरतिभूतेषु गुहायां विश्वमूर्तिशर्वं यज्ञासं मयत्कारकं तत्त्वं विष्णत्वं ब्रह्मात्मं प्रजापतिवन्दतावः भोज्य देवसंविदं ब्रह्मभोर्भुवस्वरं विधानसर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमे अस्तु सदा शिवं वेदो सुवर्णदिव्य मंत्रपुष्पं प्रदक्षिणनमस्कार साष्टांगनमस्कार अपराधनमस्कार पूजां समर्पयामि श्रीमात्रे मंत्रपुष्पं भक्तिहीनं परमेश्वरी यत्पूजनं यादेव पूजनं तस्मिन् यद्यावाहनं ऋषोदयपूजां समर्पयामि